ओम वक्रतुंड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। मन्नाथ श्री जगन्नाथो मद्गुरु श्री जगद्गुरुः ममात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। ओम शांति शांति शांति। सर्वेभ्यो नमस्कारः, शुभ सायम्। अयमस्माकं सप्तदशः पाठः अस्ति। तर्हि अस्मिन् मासे गतमासे च अस्माभिः किं किं पठितं? द्वितीया विभक्तिः, तृतीया विभक्तिः, चतुर्थी विभक्तिः च। तर्हि अद्य किं पठामः? अद्य वयं पंचमी विभक्तिं पठामः। तस्य पत्रं, पंचमी विभक्तेः पत्रम् अस्माकं गणे स्थापितम् अस्ति। तद् भवन्तः उद्घाटयन्तु स्वेषु स्वेषु यन्त्रेषु। अहमपि अत्र दर्शयामि। पंचमी विभक्तिः। तर्हि अत्र किं लिखितम् अस्ति? अहं पठामि अद्य। विभागः। विभागः ಅಂದ್ರೆ ಏನು? ಒಂದರಿಂದ ಬೇರ್ಪಡುವುದು ಮಹೋದಯ. सेपरेशन इन इंग्लिश, सेपरेशन। विभागः। यदा विभागः भवति, इदानीं सेपरेशन ಅಂದ್ರೆ ಮುಂಚೆ ಒಟ್ಟಿಗಿರಬೇಕು, ಅದಾದ್ಮೇಲೆ ಸಪರೇಷನ್, ಆವಾಗ ಇದೊಂದು ಭಾಗ ಆಗುತ್ತೆ, ಇದೊಂದು ಭಾಗ ಆಗುತ್ತೆ ಅಲ್ವಾ? ವಿಭಾಗಃ ಯದಾ ಭವತಿ ತದಾ ಯಹ ಅವಧಿಭೂತಃ ಭವತಿ ತಸ್ಯ ಪಂಚಮೀ ವಿಭಕ್ತಿಃ ಭವತಿ। इदानीं भवन्तः एवं चिन्तयन्तु। एकः वृक्षः अस्ति। इदानीं वृक्षतः विभागः भवति। कस्य विभागः भवति? पर्णस्य विभागः भवति। वृक्षः तथैव तिष्ठति, किन्तु कस्य विभागः भवति? अत्र पत्रस्य। कस्य विभागः भवति? पत्रस्य विभागः। पत्रस्य विभागः भवति। अतः वाक्ये पत्रं पंचमी विभक्तिं प्राप्नोति। वृक्ष क्षम्यतां पत्रं पंचमी विभक्तिं न प्राप्नोति। इदानीं पत्रं, पत्रस्य विभागः भवति, किन्तु वृक्षः तथैव तिष्ठति। So the leaf got separated from the tree. वृक्षात् पत्रस्य विभागः अभवत्। तर्हि ಯಾದರಿಂದ ಸಪರೇಷನ್ ಆಗುತ್ತೋ ಅದು ಪಂಚಮಿ ವಿಭಕ್ತಿ ತಗೊಳ್ಳುತ್ತೆ। ಸೊ ಈ ಟ್ರೀ ಅನ್ನೋದು ಪಂಚಮಿ ವಿಭಕ್ತಿ ತಗೊಳ್ಳುತ್ತೆ। ವೃಕ್ಷಾತ್ ಪಂಚಮಿ ವಿಭಕ್ತಿ, ಪರ್ಣಂ ಪ್ರಥಮಾ ವಿಭಕ್ತಿ, ಪತತಿ। ವೃಕ್ಷಾತ್ ಪರ್ಣಂ ಪತತಿ, ಯಾದರಿಂದ ಸಪರೇಷನ್ ಆಗುತ್ತೋ ಅದು ಪಂಚಮಿ। ದ ಪಾಯಿಂಟ್ ಫ್ರಮ್ ವೇರ್ ದ ಸಪರೇಷನ್ ಟೇಕ್ ಪ್ಲೇಸ್, ದಟ್ ವಿಲ್ ಟೇಕ್ ಪಂಚಮಿ ವಿಭಕ್ತಿ। पंचम्यर्थे तः इति प्रयोगः सरलः। तः इत्येतत् अव्ययम्, अतः सर्वेषु लिंगेषु तस्य समानं रूपम्। ಈ ಒಂದು ವಾಕ್ಯ ನಮ್ಗೆ ಏನು ಹೇಳುತ್ತಂದ್ರೆ, ಇವಾಗ ವೃಕ್ಷಾತ್ ಅಂತ ಬರೆದ್ವಿ ಪಂಚಮಿಗೆ. ನೀವು ಸಂಭಾಷಣಾ ಶಿಬಿರದಲ್ಲಿ ಇಲ್ಲ ಅಂದ ಪ್ರವೇಶದಲ್ಲಿ ಕಲ್ತಿರ್ಬೋದು. ಇದಕ್ಕೆ ಇನ್ನೊಂದು ರೀತಿ ಹೇಳ್ಬೋದು ಪಂಚಮಿ, ವೃಕ್ಷತಃ। ಇವಾಗ ಗೃಹಾತ್ ಅನ್ನೋದಕ್ಕೆ ಏನ್ ಬರೀಬಹುದು? ಗೃಹತಃ। ಗೃಹತಃ। ಇವಾಗ ಈಕಾರ ಅಂತ ಸ್ತ್ರೀಲಿಂಗ ಪದಂ ತಗೊಂಡ್ರೆ ನದ್ಯಾಹ, ಅದೇ ತಹ ಅಂತ ಯೋಜಿಸಿದ್ರೆ ನದಿತಃ। ನದೀತಃ। ನದೀತಃ ಸುಮ್ನೆ विभक्ति रूपं प्रातिपदिकं भवति, तदनन्तरं तः इति लेखनीयम्। अथवा शक्त्याः इति पंचमी विभक्ति रूपं तः इति योजयामः चेत् शक्तितः।
शक्तितः शक्तितः वृक्षतः गृहतः नदीतः शक्तितः एतत् सरलोपायः अस्ति एतत् साक्षात् पञ्चमी विभक्ति रूपम् अस्ति सरलः उपायः पञ्चमी विभक्ति रूपम् आम् प्रश्नः महोदय एकवचनके मात्र बहुवचनके इदानीं नदीतः इत्यस्य कः अर्थः उत्तमः प्रश्नः इदानीं नदीतः नदीतः इति पदस्य अर्थः अस्ति एकवचने द्विवचने बहुवचने समानं रूपं त्रिषु वचनेषु समानं रूपं नदीतः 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 मनसि अस्माकं मनसि द्विवचन अस्ति चेदपि नदीतः बहुवचनम् इष्टं चेदपि नदीतः इत्येव त्रिषु वचनेषु समानं रूपम् स्पष्टं वा उत्तरं प्राप्तं वा राधिका भगिनी अस्तु इदानीम् अभ्यासः गोविन्दस्य गृहे कश्चन कार्यक्रमः आसीत् कार्यक्रमार्थं विभिन्नस्थलेभ्यः विभिन्नाः जनाः आगताः कः कुतः आगतवान् इति अधः निर्दिष्टम् अस्ति तद् आधारेण वाक्यानि रचयत मैसूरुनगरम् मैसूरुनगरात् कः आगच्छति मातुलः आगच्छति मैसूरुतः मातुलः आगतवान् इदानीं द्वितीयं वाक्यं राधिका भगिनी काशीतः अनुजः आगतवान् काशीतः अनुजः आगतवान् सत्यप्रेमा भगिनी अग्रिमं वाक्यं केदारतः स्नेहितः आगतवान् उत्तमम् अवन्ती भगिनी मद्रासतः भगिनी आगतवती आगतवती साधु इदानीं मेघना भगिनी तिरुवनन्तपुरतः अग्रजः आगतवान् उत्तमं योगानंद महोदय पुणेतः आग्नेयः आगतवान् आग्नेयः आगतवान् उत्तमं रूपालक्ष्मी भगिनी हरि ओम रूपालक्ष्मी भगिनी सर अदेनु आन ಮಾಡಕ ಆಗ್ತಾ ಇರಲಿಲ್ಲ कलकत्तातः अनुजा आगतवती उत्तमं कालटितः गुरुः आगतवान् नागरत्न भगिनी आगतवती वा आं महोदय तर्हि भवती वद आं लास्ट टू आं महोदय ग्रामतः पितामहः आगतवान् उत्तमम् अग्रिमं हैदराबादतः मातामही आगतवती उत्तमम् इदानीं तः इति योजनेन मूलशब्दस्य पञ्चमे विभक्ति रूपं न ज्ञायते तः इति सरलोपायः यदि तः न योजनीयः तर्हि मैसूर चिन्ता नास्ति अत्र नगराणां पदानि किल अत्र तः इत्येव भवतु अस्तु चिन्ता नास्ति अग्रे गच्छामः अत्र कुर्मः अत्र तः इति मास्तु अस्मिन् भागे तः इत्यस्य प्रयोगः मास्तु गोविन्दस्य गृहस्य कार्यक्रमार्थं विविधस्थानतः विविधानि वस्तूनि आनीतानि many things are being brought from different places for the program in Govinda's house kasmat kim anitam what has been brought from where iti adah nirdishtam asti is indicated below tadadharena basing upon that vakyani rachayata write the sentences
आपणतः तण्डुलाः आनीताः. इदानीं no using taha. You should not use taha now because taha is very easy. Now I want you to use the panchami vibhakti roopam. Ramah ramat. Okay. So vittakoshah dhanam. Yoganand Mahodaya. वित्तकोशात् धनम् आनीताः. Dhanam. धनं Dhanam आनीतम्. आनीतम्. तो हि अत्र कर्मणि प्रयोगः अस्ति. तण्डुलाः आनीताः, धनम् आनीतम्. आनीतम्. अस्तु महोदय. इतोपि एकं वाक्यम्. इदानीं विपणिः इति पुल्लिङ्गपदमस्ति. अहमेव महोदय. भवानेव. विपणिः इति इकारान्तः मतिशब्दवत्. विपणिः. एवं शक्त्याः मत्याः. न श्रूयते योगन् महोदय. भवतः ध्वनिः न श्रूयते. किं भवति? विपणिः इत्यस्य पञ्चमी विभक्ति रूपं विपण्याः. विपणेः और विपण्याः. अत्र हरेः पुल्लिङ्गपदमस्ति. हरेः अतः विपणेः. यदि स्त्रीलिङ्गं पदि अस्ति शक्तिः मतिः तदा मत्याः शक्त्याः. पुल्लिङ्गं पदमस्ति विपणिः अतः विपणेः. हरेः कवेः विपणेः. सम्यक् न श्रूयते. किञ्चित् किञ्चिदेव श्रूयते. तर्हि विपणेः शाकाः आनीताः. आनीताः. उत्तमम्. इदानीम् अग्रिमं द्वयं सत्यप्रेमा भगिनी. उद्यानम् आम्रपर्णानि, मित्रगृहं वस्त्रकटाः. उद्यान फलं फलात्. उदानात् उद्यानात् आम्रपर्णानि आनीतानि. उत्तमम्. आनीतानि. उत्तमम्. अग्रिमं मित्रगृहात् वस्त्रकटाः. वस्त्रकटाः आनीताः. आनीताः. उत्तमं. साधु. इदानीम् अवन्ती भगिनी वाक्यद्वयं. प्रतिवेशी गृहात् पात्राणि आनीत. I don't know about this. आनीताः. No, आनीतानि. पात्राणि आनीतानि. पात्राणि is leaves. Vessels. vessel. Oh, vessels. अच्छा पात्रेಗಳು. Okay, fine, fine. शाला. प्रतिवेशी गृहं नाम नेबर् इति अर्थः. प्रतिवेशी गृहं. वेशी गृहम्. Okay, okay. प्रतिवेशी गृहं नेबर्. Neighbor's house. Mala will be like Rama. Shala is शाला like रमा. आमां सत्यम्. शालायाः दीर्घपीठानि. What is दीर्घपीठानि? Peetham, what they put on floor now, some small table like that. अच्छा अच्छा. Okay. So So maybe these शालायाः are long peethams. दीर्घपीठानि. दीर्घपीठानि स्थापयति. I'm not sure. आनीतानि. You have to say right. Pattern. Okay, sorry. आनीतानि. इदानीं वाक्यत्रयं नागरत्न भगिनी.
ग्रामः ग्रामात् ग्रामात् कदलीपत्राणि आनीतानि उत्तमम्। जला महोदय हा, कः संशयः योगानन्द महोदय? महोदय शालायाः शालायै नो महोदय श्रुति शालायै शालायै इति चतुर्थी विभक्तिः, अधुना पंचमी विभक्तिः शालायाः। अग्रे ओके जला गा रात् गृहं गृहं गृहात् जलागारं जलागारात् जलागारात् जलम् आनीतम् केन्द्रात् क्षीरम् आनीतम् क्षीरकेन्द्रात् क्षीरम् आनीतम् क्षीरम् आनीतम्। उत्तमम् उत्तमम्। एतानि सर्वाणि वाक्यानि 10 वाक्यानि कर्मणि सन्ति। कर्मणि अतः क्रियापदं कर्मपदम् अनुसरति। क्रियापदं डस् नाट् फॉलो द कर्तृपदं कर्मपदं। धनम् आनीतं नपुंसकलिंगं नपुंसकलिंगं। शाकाः पुल्लिंग बहुवचनम्, आनीताः पुल्लिंग बहुवचनम्। आम्रपर्णानि नपुंसकलिंगं बहुवचनम्, आनीतानि नपुंसकलिंगं बहुवचनं। किन्तु अत्र कर्तरि वाक्यानि कर्तरि, that is why it was agatavan for matulaha, for bhagini it was agatavati, for bhagineyah agatavan, for anuja agatavati. It was following not the karma padam but it was following the kartrupadam. In kartari kriyapadam follows kartrupadam. In karmani kriyapadam follows which one? कर्मपदम् Karmapadam. कर्मपदम् उत्तमम्। इदानीम् अग्रे गच्छामः। So this is the first scenario, separation. Here also items are getting separated from their fixed places. Dhanam is getting separated from Vittakoshaha, bank. Tandulaha, rice grains are getting separated from the shop, Apanaha. From Udyanam, garden, Amraparnani are getting separated. From friend's house, cloth bundle is getting separated. From Jalagaram, water resource center, Jalam is getting separated. From village, Kadali Patrani, banana leaves are getting separated. So whatever is fixed, this particular column, Panchami Vibhakti, from which things are getting separated, the fixed element, from which things get separated, that takes Panchami. Like the tree from which the Parna is falling takes Panchami Vibhakti, the shop, the bank, the market, the friend's house, the garden, neighbor's house, Shala, village, Jalagaram, Kshira Kendram has taken Panchami Vibhakti. So this is our first use case. The first use case of where Kutra Panchami Vibhaktihi. Yatra Vibhagaha bhavati tatra Panchami Vibhaktihi. स्पष्टं वा मित्राणि? प्रश्नः अस्ति वा? स्पष्टम् अस्तु, महोदय। अग्रे गच्छामः। अधुना द्वितीयः सन्दर्भः, द्वितीयः प्रसङ्गः, यत्र भीतिः अस्ति। भीतिः इत्युक्ते भयं, फियर्। So let's say there is one lion and there is a boy. The boy is facing fear because of lion. So this lion will be in Panchami Vibhakti. Whatever is the source of fear, yadarinda bhaya aktidyo, source of fear, that will be in Panchami Vibhakti. Atra vakyam pashyantu, Vyagrat, Vyagha nama tiger. Vyagrat, Panchami Vibhakti. Janaha bhitaha bhavanti. Vyagrat janaha bhitaha bhavanti. Source of fear.
व्याघ्रः पंचमी विभक्तिं प्राप्नोति। कः कस्मात् भीतः इति अधः निर्दिष्टम् अस्ति, तदाधारेण वाक्यानि रचयत। रावणः रामात् भीतः अस्ति। अत्र तः इति सरलम् अस्ति, वयं सरलं मार्गं न अनुसरामः, वयं साक्षात् पंचमी विभक्तेः रूपस्य प्रयोगं कृत्वा वाक्यस्य रचनां कुर्मः। अस्तु, इदानीं चत्वारि अपि वाक्यानि राधिका भगिनी वदतु। रावणः रामात् भीतः अस्ति। सम्यक् महोदय। सम्यक् अस्ति। महाराजः शत्रोः भीतः अस्ति। सर्वे पश्यन्तु, शत्रोः, क्षम्यतां, शत्रोः इति उकारान्तं पदं। शत्रुः, गुरुः, पंचमी विभक्ति रूपं भवति गुरोः, शत्रोः। उत्तमं। महाराजः शत्रोः किं भवति? भीतः अस्ति। भीतः अस्ति। अग्रिमं वाक्यं। चोरः आरक्षकात् भीतः अस्ति। पुनः। चोरः आरक्षकात् भीतः अस्ति। सम्यक्, आरक्षकात् भीतः अस्ति। बालकः पिशाचात् भीतः अस्ति। पिशाचात् भीतः अस्ति। सम्यक्। सर्वे केवलं शृण्वन्ति, पश्यन्ति वा, लिखन्ति अपि वा? कः कः न लिखति? चलनचित्रं नास्ति। ಇದು ಚಲನಚಿತ್ರ ಅಲ್ಲ, ಬರಿಬೇಕು. ಪಾಠ ಸಮಯದಲ್ಲಿ ಬರಿಬೇಕು. ರೇಡಿಯೋನೂ ಅಲ್ಲ, ಚಲನಚಿತ್ರನೂ ಅಲ್ಲ, ಪಾಠ ಬರಿಬೇಕು. ಅಗ್ರಿಮಂ ವಾಕ್ಯಂ। सज्जनः दुर्जनात् भीतः अस्ति। उत्तमम्। अत्र प्रश्नः अस्ति वा, संशयः अस्ति वा मित्राणि? Yeah, this Shatru, like Pitru, they have given us Pituhu. Could it be the same? No. This is Shatruhu, like Guruhu. Okay. Whereas in the case of Pitru, it is Rikaranta. Pitru, here it is U. Tru. Okay, Tru and Tru. We should not pronounce this as P-tru. P-tru is wrong. Pitru shabdah. Pitru shabdah na, Pitru shabdah. Pitru, okay. Yes. ऋकारन्तः शब्दः। अन्यः प्रश्नः? अस्तु, तर्हि अग्रे गच्छामः। अस्य एव इतोपि पञ्चवाक्यानि सन्ति। मेघना भगिनी एतानि पञ्चवाक्यानि वद। अत्र बहुवचने अस्ति, अतः सम्यक् दृष्ट्वा वदतु। देवाः राक्षसेभ्यः भीताः सन्ति। वेरी गुड। राक्षसेभ्यः, उत्तमं। राक्षसेभ्यः। जनाः चोरेभ्यः भीताः सन्ति। गुड। सर्वे कष्टेभ्यः भीताः सन्ति। गुड। अजाः व्याघ्रेभ्यः भीताः सन्ति। गुड। वयं दुष्टेभ्यः भीताः सन्ति स्मः। न स्मः। अस्तु। बिकास् वयम् अस्ति किल, अतः स्मः। वेरी गुड, एक्सलेंट। अत्र देवाः, राक्षसाः, जनाः, चोराः, सर्वे कष्टानि। अजाः नाम गोट। सो अजाः नाम गोट्स।
वयं वि दुष्टाः बैड पीपल अत्र प्रश्नः अस्ति वा मित्राणि महोदय ताः प्रयोगದಲ್ಲಿ ಹೇಗೆ राक्षसतः भीताः सन्ति जनाः चोरतः एवं चोरतः कष्टतः बहुवचने अपि समानं रूपं व्याघ्रतः दुष्टतः बहुवचने द्विवचने एकवचने राक्षसतः that is why this taha is very easy ekavachanam dvivachanam bahuvachanam same form for panchami vibhakti so we learned both saralah upayah api drishtah sakshat roopam api asmabhihi abhyastha agre gachamah so the second scenario is yatra bhavati source of fear ಯಾದರಿಂದ ಭಯ ಆಗುತ್ತೋ ಅದು ಪಂಚಮಿ ವಿಭಕ್ತಿ ರೂಪವನ್ನು ಸ್ವೀಕರಿಸುತ್ತೆ ಇದಾನಿಂ ತೃತೀಯಃ ಸಂದರ್ಭಃ ಯದಾ ರಕ್ಷಣಂ ಭವತಿ ತದಾ ಯಸ್ಮಾತ್ ರಕ್ಷಣಂ ಪ್ರಾಪ್ಯತೆ ತಸ್ಯ ಪಂಚಮಿ ವಿಭಕ್ತಿಃ ಭವತಿ ದೇವಃ ಅಪಾಯಾತ್ ಮಾಂ ರಕ್ಷಿತವಾನ್ ಅಪಾಯಃ ಅಂದ್ರೆ ಡೇಂಜರ್ ಯಾದರಿಂದ ರಕ್ಷಣೆ ಪ್ರಾಪ್ತಿ ಆಯಿತೋ ಅದು ಪಂಚಮಿ ವಿಭಕ್ತಿ that from which you have been protected that takes panchami vibhakti so here God protected me from what from danger so danger another panchami vibhakti apayat mam rakshitavan विष्णुः मकरः क्रोकोडैल गजेन्द्रः एलिफेंट विष्णुः मकरात् गजेन्द्रं रक्षितवान् गजेन्द्र मोक्षः सर्वे जानन्ति किल गजेन्द्र मोक्ष कथां जानामि महोदय जानामि रक्षकः अस्ति विष्णुः कस्मात् विष्णुः रक्षति मकरात् विष्णुः रक्षति मकरात् विष्णुः कं रक्षति कं जनं रक्षति गजेन्द्रं रक्षति विष्णुः मकरतः अथवा मकरात् गजेन्द्रं रक्षितवान् त्रीणि वाक्यानि नागरत्ना भगिनी राजः राजा इति पुल्लिङ्गं राजा शत्रुतः इति शत्रुतः is also correct but साक्षात् रूपं गुरोः गुरोः गुरुः गुरोः शत्रुः शत्रोः एक्सेलेंट राजा शत्रोः जनान् रक्षितवान् वेरी गुड एक्सेलेंट जनान् रक्षितवान् द्वितीयम् अग्रिमं वाक्यं रामः रावणः रावणतः अथवा alternate form रामः रामात् रावणः रावणात् सीतां रक्षितवान् उत्तमं वेरी गुड अग्रिमं वाक्यं बालकः अपायतः I don't want taha I don't want the easy form I want the actual panchami vibhakti roopam
Like Ravanah, same. Apayah, Ravanah. Apaya. Apaya. No, I'm not getting. Ayat. Apaya. Apayat. Oh, apayat. Apayat. Bhaginim rakshitavan. Bhaginim Rakshitavan. Excellent. Next 3 sentences. Avanti Bhagini. आरक्षकाः चोरेभ्यः जनान् रक्षितवान् Rakshitavan. सारी रक्षितवती Rakshitavati. नो आरक्षकाः इस् प्लूरल् रक्षितवन्तः रक्षितवन्तः Rakshitavantah. Rakshitavantah. Rakshitavan. Rakshitavantau. Rakshitavantah. Punaha vadami. Rakshitavan. Rakshitavantau. Rakshitavantah. देवः देवः कष्टेभ्यः साधु. देवः कष्टेभ्यः भक्ताः रक्षितवन्तः. Bhaktaha is which lingam? देवः Bhaktaha, you have taken it to be which lingam? Bhaktaha. I have taken it as pullinga only. If it is pullingam, then it has to be bhaktan rakshati, no? Bhaktan. Oh yeah. Okay. Bhaktan. It can't be prathama vibhakti, no? Sorry. But if you take it as strilinga, No. then what is the dvitiya vibhakti bahuvachanam rupam? That will be भक्ताः Bhaktaha only. Lata late lataha, latam late lataha, rama rame ramaha, ramam rame ramaha. Pullinge bhaktan, strilinge bhaktaha. Purnam vakyam vadatu bhagini idanim. yes. Devah kashtebhyah bhaktan rakshitavan. Uttamam. Agrimam vakyam. Indrah दानवेभ्यः देवान् sorry देवाः it is so it has to be Indraha devan rakshati. Devan ityeva correct. okay devan rakshitavan because it is Indra. Uttamam. Antimam vakyam api bhavati eva vadatu. Krishnah कौरवेभ्यः पाण्डवान् रक्षितवान्. उत्तमम्. इदानीं प्रश्नः अस्ति वा अत्र अस्मिन् विभागे? रक्षितवन्तः महोदय पाण्डवान् कृष्णः कर्ता अस्ति. कृष्णः कर्ता एकः एव अस्ति. अतः कृष्णः रक्षितवान्. कर्तरी क्रियापदं कर्तारम् अनुसरति. केवलम् अस्मिन् वाक्ये बहुवचने कर्तारः सन्ति. अन्यत्र सर्वत्र एकः एव कर्ता. विष्णुः, राजा, रामः, बालकः एकवचनम्. आरक्षकाः बहुवचनम्. अतः रक्षितवन्तः. देवः, इन्द्रः, कृष्णः एकवचनम्. अत्रापि एकवचनम्. केवलम् अत्र बहुवचनम्. अग्रे गच्छामः. अयं चतुर्थः सन्दर्भः, 4th instance. बहिः आरभ्य ऋते पूर्वं परः. अत्र कति पदानि सन्ति? 1 2 3 4 5. 5 पदानि सन्ति. बहिः आरभ्य ऋते पूर्वं परः. बहिः नाम किम्? औट्सैड्. आरभ्य
स्टार्ट आरम्भ आरम्भः आरभ्य स्टार्टिंग फ्रॉम इति अर्थः स्टार्टिंग फ्रॉम ऋते ऋते इत्यस्य अर्थः अस्ति विना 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 ऋते is equal to विना same meaning ऋते and विना पूर्वम means before परः means subsequent कः प्रश्नः महोदय आरभ्यः आरभ्यः इति नास्ति आरभ्य आरभ्य लेप्पल्लि हेळोदु लेप् अस्ति तत्र लेप् प्रत्ययः अस्ति ओके रब् धातुः लेप् प्रत्ययः अस्ति इदानीम् अत्र कः प्रश्नः एकनिमिषम् क्लास् లో ఉండా యాల్మా వస్తాను प्रश्नः कः मेघना भगिनी एते सर्वं अव्ययः पदानि किम् आमामाम् अव्ययानि बहिः अव्ययम् अस्ति आरभ्य लेप् प्रत्ययः अस्ति चेत् अव्ययं ऋते अपि अव्ययं पूर्वम् इति अव्ययं नास्ति परः इत्यपि अव्ययं नास्ति ऋते मीन्स् व्हाट ऋते नाम विना ವಿನಾ ದ್ವಿತೀಯ ವಿಭಕ್ತಿ ಮತ್ತು ತೃತೀಯ ವಿಭಕ್ತಿನಲ್ಲಿ ಬರುತ್ತೆ ಪಂಚಮಿಲೂ ಬರುತ್ತಲ್ವಾ ಕೇಳಿಸ್ತಾ ಇಲ್ಲ ಯೋಗಾನಂದ್ ಮಹೋದಯ ದ್ವಿತೀಯ ವಿಭಕ್ತಿನಲ್ಲಿ ದ್ವಿತೀಯ ವಿಭಕ್ತಿನಲ್ಲಿ ವಿನಾ ಅಂತ ಯೂಸ್ ಮಾಡ್ತೀವಲ್ಲ ಮಹೋದಯ ಅದೇ ಅರ್ಥ ಋತೆಗುನು ಅದೇ ಅರ್ಥ ಬಟ್ ಋತೆ ಯೂಸ್ ಮಾಡ್ಬೇಕಾದ್ರೆ ಓನ್ಲಿ ಪಂಚಮಿ ವಿನಾ ಯೂಸ್ ಮಾಡಬೇಕಾದ್ರೆ 2, 3 or 5 ಮೂರು ಆಪ್ಷನ್ಸ್ ಇದೆ ಋತೆ ಬಂದಾಗ ಬರೀ ಪಂಚಮಿ ವಿಭಕ್ತಿ ವಿನಾ ಇದ್ರೆ ದ್ವಿತೀಯ ತೃತೀಯ ಆರ್ ಪಂಚಮಿ ನಡೆಯುತ್ತೆ ಬಟ್ ಮೀನಿಂಗ್ ಎಲ್ಲ ಒಂದೇ ಇರುತ್ತೆ ಮೀನಿಂಗ್ ಅರ್ಥಃ ಸಮಾನಃ इदानीं वाक्यानि पश्यामः सः गृहतः अथवा गृहात् बहिः गतवान् he went outside the house बहिः इति पदमस्ति अतः अत्र पञ्चमी विभक्तिः गुरुवासरतः आरभ्य मम ज्वरः आरभ्य इति पदमस्ति अतः अत्र पञ्चमी गुरुवासरात् आरभ्य मम ज्वरः इदानीं वाक्यरचनां कुर्मः अत्र इतोपि उदाहरणानि सन्ति देवात् ऋते ऋते इत्युक्ते विना देवात् ऋते कः भक्तं रक्षेत् ದೇವರ್ ಬಿಟ್ಟು ಇನ್ಯಾರು ಭಕ್ತವನ್ನು ರಕ್ಷಿಸಬಹುದು ಯಾರಿಗೂ ಆಗಲ್ಲ ದೇವಾತೃತೆ ಕೋ ಅಪಿ ಭಕ್ತಂ ನ ರಕ್ಷೇತ್ ಸಾಯಂಕಾಲಾತ್ ಪೂರ್ವಂ ಬಿಫೋರ್ ಸಾಯಂಕಾಲ ಭವತಾ ಆಗಂತವ್ಯಂ ವೈಶಾಖಃ ಮಾಸ ನಾಮ ಅಸ್ತಿ ಚೈತ್ರಾತ್ ಪರಃ ಚೈತ್ರ ಆದ್ಮೇಲೆ ಚೈತ್ರ ಮಾಸ ಆದ್ಮೇಲೆ ವೈಶಾಖ ಮಾಸ ಪೂರ್ವಂಗೂ ಪಂಚಮಿ ವಿಭಕ್ತಿ ಪರಹಗೂ ಪಂಚಮಿ ವಿಭಕ್ತಿ इदानीम् अत्र देवालयात् बहिः भक्ताः सन्ति इदानीं सत्यप्रेमा भगिनी पञ्चवाक्यानि आं महोदय किमर्थं जना कार्यालयतः बहिः स्थिता दृष्टे ಕಾರ್ಯಾಲಯತಃ ಅಂತ ನಾನು ಒಪ್ಕೊಳ್ಳಲ್ಲ ನನಗೆ ಇಲ್ಲ ಮಹೋದಯ ನಾನು ಅದು ಓದಿದೆ ಅಷ್ಟೇ ನಾನು ಏನು ಆನ್ಸರ್ ಹೇಳಿಲ್ಲ ಓಕೆ ಓಕೆ किमर्थं जना कार्यालयात् बहिः स्थिताः दृष्टयन्ते
दृश्यन्ते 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 तर्हि अत्र उत्तरं किम् अभवत्? कार्यालयात् कार्यालयात् वेरी गुड द्वितीयं वाक्यं डैश सप्ताह आरभ्य छात्र संख्या छात्र संख्या न्यूतना अस्ति न्यूना अस्ति सप्ताहात् आरभ्य छात्रसंख्याः न्यूना अस्ति संख्या अत्र विसर्गः नास्ति छात्रसंख्या न्यूना अस्ति एक्सलेंट अत्र किमर्थं पञ्चमी आरभ्य इति पदमस्ति अतः अत्र पञ्चमी विभक्तिः अत्र बहिः इति पदमस्ति अतः अत्र पञ्चमी उत्तमम् अग्रिमं वाक्यं पूर्वं भवान् उपहारं स्वीकरोतु पठनात् पूर्वं भवान् उपाहारं स्वीकरोतु गुड उत्थानं परं भवति देवं नमस्करोतु उत्थानात् परं भवति देवं नमस्करोतु अग्रिमं वाक्यम् आरक्षकात् ऋते दुष्टं निर्गहितुं कः निग्रहीतुं शक्नुयात् ಆರಕ್ಷಕಾತ್ ವೆರಿ ಗುಡ್ ಈ 5 ವಾಕ್ಯಗಳದ್ದು ಅರ್ಥ ಎಲ್ಲರಿಗೂ ಆಗಿದೆ all of you understood these 5 sentences please read in your mind once more and ask me if you have any doubt The second one I didn't understand. What is Nuna? Nuna less. In the beginning of the week. Now since a week the number of students is less in the class iti artha. Since 1 week. Okay. Since 1 week. शब्दम् अस्ति वा कः प्रश्नः प्रतिभा भगिनी आरक्षकात् the 5th one. Oh, so we cannot simply say Vina is the meaning. Vina will not be the correct meaning for Rute. Other than Arakshakaha, who can catch the wicked? Who else could catch the wicked? So Rute will mean that particular, I don't know how to tell in English, Rute. Other than ಅವರಲ್ಲದೆ ಇನ್ಯಾರು ಅನ್ನೋ ತರನಾ ಸರ್ ಹೌದು अत्र विना इत्येतत् दत्तम् अस्ति संस्कृतकोशे किन्तु इंग्लिश मध्ये किं दत्तम् अस्ति with the exclusion of except इति अर्थः Besides. Then the meaning will be either except or besides. Besides the police, who could catch the wicked? Dushtam. Pratibha Bhagini अस्ति वा पाठे? अस्मि महोदय
अस्तु अस्तु तर्हि अग्रिमं पञ्चवाक्यानि भवती वदतु 1 2 3 4 5 ऋते भवतः अन्य कोऽपि एवं न उक्तवान्। साधु भवतः ऋते भवतः उत्तमम् अस्यां क्रीडायां यः रेखाः बहिः गच्छति सः गाढः भवति। अत्र किं पदं भवति अत्र पञ्चमी विभक्तिरूपं किं रेखापदस्य रेखायाः रेखायाः साधु अग्रे शिक्षकः कार्यं करोति। एकनिमिषम् क्षणमेकम् क्षम्यताम् दृश्यते वा हरि ओम् अत्र अहं क्षमां याचितुम् इच्छामि यतोहि मातुः आरोग्यं किञ्चित् सम्यक् नास्ति माता मां दूरवाणीं कृतवती किञ्चित् साहाय्यं मम साहाय्यम् इच्छति मम माता अतः मातुः सेवां कर्तुम् अहं गच्छेयम् अधुना तर्हि अद्य अत्रैव पाठं समापयामि क्षम्यताम् पुनः श्वः 2 अनुवर्तनं करिष्यामः पञ्चमी विभक्तेः श्वः पुनः अभ्यासं करिष्यामः अधुना मया किञ्चित् मातुः अनारोग्यम् अस्ति सा किमपि साहाय्यम् इच्छति अतः अहं गच्छेयम् शान्तिमन्त्रम् उक्त्वा पाठं समापयामि क्षम्यतां मित्राणि सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः